ओ ब्रह्मोवाच नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोमजपादीन्यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितृः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितम् नानापकर्म कृत्वापि यस्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हति पितृप्रीतिकरैर्नित्यं सर्वकर्माण्यथार्हति इति बृहद्धर्मपुराणान्तर्गत ब्रह्मकृत पितृस्तोत्रं सम्पूर्णम्।